यज्जाग्रतो दूरमुदैति दैवं तदु सूक्तस्य तथैवैति दूरं गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु येन कर्माण्यपसो मनिषिणो यज्ञे कृण्वन्ति विदथेषु धीराः सत्पूर्वं यक्षमन्त प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तर्मृतं प्रजासु यस्मान्न ऋते किंचन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं हुतं भुवनं भविष्यत परिगृहीतममृतेन सर्वम् येन यज्ञस्तायते सप्तभूता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् रुचः सामयजुंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिश्चित्तं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुसारथिरश्वा आनि वै यन्मनुष्याने नियतेभिशुभिर्वाजिन इव हृत्प्रतिष्ठं यज्जिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु।